ते तं प्रदक्षिणं कृत्वा दिशापालं महागजं मानयन्तो हि ते राम जग्मुर्भित्वा रसातलम् ततः पूर्वां दिशं भित्वा दक्षिणां बिभिदुः पुनः दक्षिणस्यामपि दिशि ददृशुस्ते महागजम् महापद्मं महात्मानं सुमुहत्पर्वतोपमं शिरसा धारयन्तं गां विस्मयं जग्मुरुत्तमम् ते तं प्रदक्षिणं कृत्वा सगरस्य महात्मनः षष्टिः पुत्र सहस्राणि पश्चिमां बिभिदुर्दिशम् पश्चिमायामपि दिशि महान्तम् अचलोपमं दिशागजं सौ मनसं ददृशुस्ते महाबलाः